सूत्रस्थानं चतुर्थोऽध्यायः। अथातः षड्विरेचनशताश्रितीयमध्यायं व्याख्यास्यामः। इतिहस्माः भगवानात्रेयः। इह खलु षड्विरेचनशतानि भवन्ति। षड्विरेचनाश्रयाः पञ्चकषाययोनयः। पञ्चविधं कषायकल्पनं। पञ्चाशन्महाकषायः। पञ्चकषायशतानि इति संग्रहः। षड्विरेचनशतानि इति यदुक्तं तदिह संग्रहेणोदाहृत्य विस्तरेण कल्पोपनिषदि व्याख्यास्यामः। त्रयस्त्रिंशद्योगशतं प्रणीतं फलेषु 39 योगः। 45 धामार्गवः षष्टिधा भवति योगयुक्तः। कुटजस्त्वष्टादशधा योगमेति। कृतवेधनं षष्टिधा भवति योगयुक्तम्। श्यामात्रिवृद्योगशतं प्रणीतं दशापरे चात्र भवन्ति योगाः। चतुरङ्गुलो 12धा योगमेति। लोध्रं विधौ 16 योगयुक्तम्। महावृक्षो भवति 20 योगयुक्तः। 39 सप्तला शङ्खिन्योर्योगः। 48 दन्ती द्रवन्त्योः इति षड्विरेचनशतानि। षड्विरेचनाश्रया इति क्षीरमूलत्वक्पत्रपुष्पफलानीति। पञ्चकषाययोनय इति मधुरकषायोम्लकषायः, कटुकषायस्तिक्तकषायः, कषायकषायश्चेति तन्त्रे संज्ञा। पञ्चविधं कषायकल्पनमिति तद्यथा स्वरसः, कल्कः, श्रितः, शीतः, फाण्टः, कषाय इति। यन्त्रनिष्पीडिताद्रव्याद्रसः स्वरस उच्यते। यः पिण्डो रसपिष्टानां स कल्कः परिकीर्तितः। वह्नौ तु क्वथितं द्रव्यं श्रुतमाहुश्चिकित्सकः। द्रव्यादापोत्थितात्तो ये प्रतप्ते निशि संस्थितात्। कषायो योऽभिनिर्याति स शीतः समुदाहृतः। क्षिप्तोष्णतो ये मृदितं तत्फाण्टं परिकीर्तितम्। तेषां यथापूर्वं बलाधिक्यम्। अतः कषायकल्पना व्याध्यातुर्बलापेक्षिणी। न त्वेवं खलु सर्वाणि सर्वत्रोपयोगीनि भवन्ति। 50 इति यदुक्तं तदनु व्याख्यास्यामः। तद्यथा जीवनीयो, बृंहणीयो, लेखनीयो, भेदनीयः, सन्धानीयो, दीपनीय इति षट्कः कषायवर्गः। बल्यो, वर्ण्यः, कण्ठ्यो, हृद्य इति चतुष्कः कषायवर्गः। तृप्तिघ्नोर्षोघ्नः, कुष्ठघ्नः, कण्डूघ्नः, कृमिघ्नो, विषघ्न इति
षट्कः कषायवर्गः। स्तन्यजननः स्तन्यशोधनः शुक्रजननः शुक्रशोधना इति चतुष्कः कषायवर्गः। स्नेहोपगः स्वेदोपगो वमनोपगो विरेचनोपग आस्थापनोपगोऽनुवासनोपगः शिरोविरेचनोपग इति सप्तकः कषायवर्गः। छर्दिनिग्रहणस्तृष्णानिग्रहणो हिक्कानिग्रहण इति त्रिकः कषायवर्गः। पुरीशसंग्रहणीयः पुरीशविरजनीयो मूत्रसंग्रहणीयो मूत्रविरजनीयो मूत्रविरेचनीय इति पञ्चकः कषायवर्गः। कासहरः श्वासहरः शोथहरो ज्वरहरः श्रमहर इति पञ्चकः कषायवर्गः। दाहप्रशमनः शीतप्रशमनः उदरप्रशमनोऽङ्गमर्दप्रशमनः शूलप्रशमन इति पञ्चकः कषायवर्गः। शोणितस्थापनो वेदनास्थापनः संज्ञास्थापनः प्रजास्थापनो वयःस्थापन इति पञ्चकः कषायवर्गः। इति 50 महाकषाया। महतां च कषायाणां लक्षणोदाहरणार्थं व्याख्याता भवन्ति। तेषामेकैकस्मिन् महाकषाये दशावयविकान् कषायान् अनुव्याख्यास्यामः। तान्येव 5 कषायशतानि भवन्ति। तद्यथा जीवकर्षभकौ मेदा महामेदा काकोली क्षीरकाकोली मुद्गपर्णी माशपर्ण्यौ जीवन्ति मधुकमिति दशेमानि जीवनीयानि भवन्ति। क्षीरिणी राजक्षवकाश्वगन्धा काकोली क्षीरकाकोली वाट्यायनी भद्रौदनी भारद्वाजी पयस्यर्ष्यगन्धा इति दशेमानि बृह्णणीयानि भवन्ति। मुस्तकुष्ठ हरिद्रा दारुहरिद्रा वचातिविषा कटुरोहिणी चित्रक चिरबिल्व हैमवत्य इति दशेमानि लेखनीयानि भवन्ति। सुवहार्कोरुबुकाग्निमुखी चित्रा चित्रक चिरबिल्व शङ्खिनी शकुलादनी स्वर्णक्षीरिण्य इति दशेमानि भेदनीयानि भवन्ति। मधुक मधुपर्णी पृश्निपर्ण्यम्बष्ठकी समङ्गा मोचरस धातकी लोध्र प्रियङ्गु कट्फलानीति दशेमानि सन्धानीयानि भवन्ति। पिप्पली पिप्पलीमूल चव्य चित्रक शृङ्गवेराम्लवेतस मरीचाजमोदाभल्लातकास्थि हिङ्गुनिर्यासा इति दशेमानि दीपनीयानि भवन्ति। इति षट्कः कषायवर्गः। ऐन्द्रिर्षभ्यतिरसर्ष्य प्रोक्ता पयस्याश्वगन्धा
स्थिरा रोहिणी बलातिबला इति दशेमानि बल्यानि भवन्ति। चन्दन तुङ्ग पद्मकोशीर मधुक मञ्जिष्ठा सारिवा पयस्या सिता लता इति दशेमानि वर्ण्यानि भवन्ति। सारिवेक्षुमूल मधुक पिप्पली द्राक्षा विदारी कैटर्य हंसपादी बृहती कण्टकारिका इति दशेमानि कण्ठ्यानि भवन्ति। आम्राम्रातकलिकुच करमर्द वृक्षाम्लाम्लवेतस कुवल बदर दाडिम मातुलुङ्गानीति दशेमानि हृद्यानि भवन्ति। इति चतुष्कः कषायवर्गः। नागर चव्य चित्रक विडङ्ग मूर्वा गुडूची वचा मुस्त पिप्पली पटोलानीति दशेमानि तृप्तिघ्नानि भवन्ति। कुटज बिल्व चित्रक नागरातिविषाभया धन्वयासक दारुहरिद्रा वचा चव्यानीति दशेमान्यर्षोघ्नानि भवन्ति। खदिराभयामलकहरिद्रारुष्कर सप्तपर्णारग्वध करवीर विडङ्ग जातिप्रवाला इति दशेमानि कुष्ठघ्नानि भवन्ति। चन्दन नलद कृतमाल नक्तमाल निम्ब कुटज सर्षप मधुक दारुहरिद्रा मुस्तानीति दशेमानि कण्डूघ्नानि भवन्ति। अक्षीव मरिच गण्डीर केबुक विडङ्ग निर्गुण्डी किणिहि श्वदंष्ट्रा वृषपर्णिका खुपर्णिका इति दशेमानि कृमिघ्नानि भवन्ति। हरिद्रा मञ्जिष्ठा सुवहा सूक्ष्मैला पालिन्दी चन्दन कतक शिरीष सिन्धुवार श्लेष्मातका इति दशेमानि विषघ्नानि भवन्ति। इति षट्कः कषायवर्गः। वीरण शालि षष्टिकेक्षुवालिका दर्भ कुश काश गुन्द्रेत्कट कतृण मूलानीति दशेमानि स्तन्यजननानि भवन्ति। पाठा महौषध सुरदारु मुस्त मूर्वा गुडूची वत्सकफल किराततिक्तक कटुरोहिणी सारिवा इति दशेमानि स्तन्यशोधनानि भवन्ति। जीवकर्षभक काकोली क्षीरकाकोली मुद्गपर्णी माशपर्णी मेदा वृद्धरुहा जटिला कुलिंगा इति दशेमानि शुक्रजननानि भवन्ति। कुष्ठैलवालुक कट्फल समुद्रफेन कदम्ब निर्यासेक्षुकाण्डेक्ष्विक्षुरक वसुकोशीराणीति दशेमानि शुक्रशोधनानि भवन्ति। इति चतुष्कः कषायवर्गः। मृद्वीका
मधुका मधुपर्णी मेदा विदारी काकोली क्षीरकाकोली जीवक जीवन्ती शालपर्ण्य इति दशेमानि स्नेहोपगानि भवन्ति। शोभाञ्जनकैरण्डार्क वृश्चिर पुनर्नवा यवतिलकुलत्थ माश बदराणीति दशेमानि स्वेदोपगानि भवन्ति। मधु मधुक कोविदार कर्बुदार नीप विदुल बिम्बी क्षणपुष्पी सदापुष्पा प्रत्यक्पुष्पा इति दशेमानि वमनोपगानि भवन्ति। द्राक्षा काश्मर्य परूषकाभयामलक बिभीतक कुवलबदर करकन्धु पीलूनीति दशेमानि विरेचनोपगानि भवन्ति। त्रिवृद्बिल्व पिप्पली कुष्ठ सर्षप वचा वत्सकफल शतपुष्पा मधुक मदनफलानीति दशेमान्यास्थापनोपगानि भवन्ति। रास्ना सुरदारु बिल्व मदन शतपुष्पा वृश्चिर पुनर्नवा श्वदंष्ट्राग्निमन्थश्योनाका इति दशेमान्यनुवासनोपगानि भवन्ति। ज्योतिष्मती क्षवक मरिच पिप्पली विडंग शिग्रु सर्षपापामार्ग तंडुल श्वेता महाश्वेता इति दशेमानि शिरोविरेचनोपगानि भवन्ति। इति सप्तकः कषायवर्गः। जम्वाम्र पल्लव मातुलुङ्गाम्ल बदर दाडिम यव यष्टिकोशीर मृल्लाजा इति दशेमानि छर्दिनिग्रहणानि भवन्ति। नागर धन्वयवासक मुस्तपर्पटक चन्दन किराततिक्तक गुडूची ह्रीबेर धान्यक पटोलानीति दशेमानि तृष्णानिग्रहणानि भवन्ति। शटी पुष्करमूल बदरबीज कंटकारिका बृहती वृक्षरुहाभया पिप्पली दुरालभा कुलीरशृङ्ग्य इति दशेमानि हिक्कानिग्रहणानि भवन्ति। इति त्रिकः कषायवर्गः। प्रियङ्ग्वनन्ताम्रास्थि कट्वङ्गलोध्रमोचरस समङ्गा धातकी पुष्प पद्मा पद्मकेशराणीति दशेमानि पुरीशसङ्ग्रहणीयानि भवन्ति। जम्बुशल्लकी त्वक्कच्छुरा मधुक शाल्मली श्रीवेष्टक भृष्टमृत्पयस्योत्पल तिलकणा इति दशेमानि पुरीशविरजनीयानि भवन्ति। जम्वाम्रप्लक्ष वट कपीतनोडुम्बराश्वत्थभल्लातकाश्मन्तक सोमवल्का इति दशेमानि मूत्रसङ्ग्रहणीयानि भवन्ति। पद्मोत्पल नलिन कुमुद सौगन्धिक पुण्डरीक शतपत्र मधुक प्रियङ्गु धातकी पुष्पाणीति दशेमानि मूत्रविरजनीयानि भवन्ति।
वृक्षादनीष्वदंष्ट्रा वसुक वशिर पाषाणभेद दर्भ कुश काश गुन्द्रेत्कटमूलानीति दशेमानि मूत्रविरेचनीयानि भवन्ति इति पञ्चकः कषायवर्गः। द्राक्षाभयामलक पिप्पली दुरालभा शृङ्गी कण्टकारिका वृश्चिर पुनर्नवातामलक्य इति दशेमानि कासहराणि भवन्ति। षटी पुष्करमूलाम्लवेतशैला हिङ्गवगुरु सुरसा तामलकी जीवन्ती चण्डा इति दशेमानि श्वासहराणि भवन्ति। पाटलाग्निमन्थ श्योनाक बिल्वकाश्मर्यकण्टकारिका बृहती शालपर्णी कृष्णिपर्णी गोक्षुरका इति दशेमानि श्वयथुहराणि भवन्ति। सारिवा शर्करा पाठा मञ्जिष्ठा द्राक्षा पीलु परूषकाभयामलक बिभीतकानीति दशेमानि ज्वरहराणि भवन्ति। द्राक्षा खर्जूर प्रियाल बदर दाडिम फल्गु परुषकेक्षु यवषष्टिका इति दशेमानि श्रमहराणि भवन्ति इति पञ्चकः कषायवर्गः। लाजा चन्दन काश्मर्यफल मधुक शर्करा नीलोत्पलोशीर सारिवा गुडूची ह्रीबेराणीति दशेमानि दाहप्रशमनानि भवन्ति। तगरा गुरुधान्यक शृङ्गवेर भूतिक वचा कण्टकार्यग्निमन्थ श्योनाक पिप्पल्य इति दशेमानि शीतप्रशमनानि भवन्ति। तिन्दुक प्रियाल बदर खदिर कदर सप्तपर्णाश्वकर्णार्जुनासनारिमेदा इति दशेमान्युदर्दप्रशमनानि भवन्ति। विदारिगन्धा कृष्णिपर्णी बृहती कण्टकारिकैरण्ड काकोली चन्दनोशीरैला मधुकानीति दशेमान्यङ्गमर्द प्रशमनानि भवन्ति। पिप्पली पिप्पलीमूल चव्य चित्रक शृङ्गवेर मरिचाजमोदाजगन्धाजाजी गण्डीराणीति दशेमानि शूलप्रशमनानि भवन्ति इति पञ्चकः कषायवर्गः। मधु मधुक रुधिर मोचरस मृत्कपाल लोध्र गैरिक प्रियङ्गु शर्करा लाजा इति दशेमानि शोणितस्थापनानि भवन्ति। शाल कट्फल कदम्ब पद्मक तुम्ब मोच शाल कट्फल कदम्ब पद्मक तुम्ब मोचरस शिरीष वञ्जुलैलवालुकाशोका इति दशेमानि वेदनास्थापनानि भवन्ति। हिङ्गुकैटर्यारिमेदा वचा चोरक वयस्था गोलोमी जटिला पलङ्कषा शोकरोहिण्य इति दशेमानि संज्ञास्थापनानि भवन्ति।
ऐन्द्री ब्राह्मी शतवीर्या सहस्रवीर्या मोघा व्यथा शिवारिष्टा वाट्यपुष्पी विश्वक्सेनकान्ता इति दशेमानि प्रजास्थापनानि भवन्ति। अमृताभया धात्री मुक्ता श्वेता जीवन्त्यतिरसा मण्डूकपर्णी स्थिरा पुनर्नवा इति दशेमानि वयःस्थापनानि भवन्ति। इति पञ्चकः कषायवर्गः। इति पञ्चकषायशतान्यभिसमस्य पञ्चाशन्महाकषाया महतां च कषायाणां लक्षणोदाहरणार्थं व्याख्याता भवन्ति। न हि विस्तरस्य प्रमाणमस्ति, न चाप्यतिसंक्षेपोऽल्पबुद्धीनां सामर्थ्यायोपकल्पते। तस्मादनतिसंक्षेपेणानतिविस्तरेण चोपदिष्टाः एतावन्तो ह्यलमल्पबुद्धीनां व्यवहाराय बुद्धिमतां च स्वालक्षण्यानुमान युक्ति कुशलानामनुक्तार्थ ज्ञानायेति। एवं वादिनं भगवन्तमात्रेयमग्निवेश उवाच। नैतानि भगवन् पञ्चकषायशतानि पूर्यन्ते, तानि तानि ह्येवाङ्गान्युपप्लवन्ते तेषु तेषु महाकषायेष्विति। तमुवाच भगवानात्रेयः। नैतदेवं बुद्धिमता द्रष्टव्यमग्निवेश। एकोऽपि ह्यनेकां संज्ञां लभते कार्यान्तराणि कुर्वन्। तद्यथा पुरुषो बहूनां कर्मणां करणे समर्थो भवति, स यद्यत् कर्म करोति तस्य तस्य कर्मणः कर्तृकरणकार्यसम्प्रयुक्तं तत्तद्गौणं नाम विशेषं प्राप्नोति। तद्वदौषधद्रव्यमपि द्रष्टव्यम्। यदि चैकमेव किञ्चिद्द्रव्यमासादयामस्तथा गुणयुक्तं यत् सर्वकर्मणां करणे समर्थं स्यात्, कस्ततोऽन्यदिच्छेदुपधारयितुमुपदेष्टुं वा शिष्येभ्य इति। तत्र श्लोकाः। यतो यावन्ति यैर्द्रव्यैर्विरेचनशतानि षट् उक्तानि सङ्ग्रहेणेह तथैवैषां षडाश्रयाः। रसालवणवर्ज्याश्च कषाय इति संहिताः। तस्मात् पञ्चविधा योनिः कषायाणामुदाहृता। तथा कल्पनमप्येषामुक्तं पञ्चविधं पुनः। महतां च कषायाणां पञ्चाशत् परिकीर्तिता। पञ्च चापि कषायाणां शतान्युक्तानि भागशः। लक्षणार्थं प्रमाणं हि विस्तरस्य न विद्यते। न चालमतिसंक्षेपः सामर्थ्यायोपकल्पते। अल्पबुद्धेरयं तस्मान्नातिसंक्षेपविस्तरः। मंदानां व्यवहाराय बुधानां बुद्धिवृद्धये। पञ्चाशत्को ह्ययं वर्गः कषायाणामुदाहृतः। तेषां कर्मसु बाह्येषु योगमाभ्यन्तरेषु च
संयोगं च प्रयोगं च यो वेद स भिषग्वरः। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने षड्विरेचनशताश्रितीयो नाम चतुर्थोऽध्यायः।